वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः प्रथमं स्वागतं याहरामि। अहं एसएलपी आञ्जनेय शर्मा। अद्य उणादयो व्युत्पन्नानि प्रातिपदिकानि इति सम्पूर्णां परिभाषां प्रत्ययग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषायाः एकदेशञ्च अध्यापयामि। परिभाषायाः शेषभागम् अनन्तरपाठे अध्यापयामि। तत्र प्रथमं पाठ्यस्य मुख्यान् अंशान् सूचयामि। अत्र पाठ्यस्य मुख्याः अंशाः एवं सन्ति। उणादयो व्युत्पन्नानि प्रातिपदिकानि इति परिभाषायाः अवतरणिका ग्रन्थविचारः, उणादयो व्युत्पन्नानि प्रातिपदिकानि इति परिभाषायाः अर्थः, परिभाषायाः ज्ञापकं किं, क्वचित् भाष्ये उणादीनां व्युत्पन्नत्वमपि सूचितं, तस्य आशयः कः, उणादयः अव्युत्पन्नानि प्रातिपदिकानि इत्येव पाणिनि सम्मतः पक्षः। अत्र शेखरकाराशय प्रदर्शनम्। अनन्तरं प्रत्ययग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषायाः अवतरणिका ग्रन्थविचारः, प्रत्ययग्रहणे इत्यादि परिभाषायाः अर्थः, लक्ष्येषु समन्वयः। एते अंशाः प्रधानतया प्रतिपाद्यन्ते। सन्दर्भवशात् अन्ये केचन अंशाः अपि तत्र भवेयुः। इदानीं प्रथमतः उणादयः अव्युत्पन्नानि प्रातिपदिकानि इति परिभाषा। एषा परिभाषा मूलकारेण परिभाषेन्दुशेखरकारेण एवं अवतारिता। ननु अतः क्रूकामि इत्यत्र कमिग्रहणेन सिद्धे कंसग्रहणं यर्थम् अत आहा इति एवं रूपेण अवतारिता एषा परिभाषा। तस्य अयं भावः। विश्वग्देवयोश्च टेरद्रियञ्चता वप्रत्यये इति एकं सूत्रमस्ति। अप्रत्ययान्ते अंशुधातौ उत्तरपदे परे विश्वक् देवशब्दयोः सर्वनाम्नश्च टेः अद्रि आदेशः स्यात् इति। तत्र अप्रत्ययः नाम सर्वलोपि क्विप् क्विनादिः। तत्र विश्वक् शब्दे उपपदे अंशुधातोः क्विप्रत्यये विश्वक् अच् इति स्थिते टेः अद्रि आदेशे विश्वद्रियङ् इति रूपम् इष्टं। तदर्थम् इदम् एवं देवद्रियङ् तद्रियङ् इत्यादि रूपाणि सिद्ध्यन्ति। इदानीं तत्र अप्रत्यये इति किमर्थम् उक्तम् इत्युक्ते विश्वगञ्चनम् इत्यादौ प्रत्ययान्ते धातौ उत्तरपदे परे वारणार्थम् अद्रियादेशवारणार्थम् अप्रत्यये इत्युक्तम्। इदानीम् अप्रत्ययग्रहणं मास्तु। अप्रत्ययग्रहण अभावेपि विश्वग्देवयोश्च टेरद्रियञ्चतौ इत्युक्तेपि अंशुधातौ परे अद्रियादेशः भवति। अंशुधातुपरत्वाभावे इत्युक्ते धातोः अधिकतया यत्किमपि वर्तते चेत् तत्र अद्रियादेशो न भवति इति खलु लभ्यते। तथा च विश्वगञ्चनम् इत्यादौ अंशुधातोः परतया अन्यः प्रत्ययोऽप्यस्ति इति कृत्वा केवलम् अंशुधातुः नास्ति इति कृत्वा तत्र अद्रियादेशवारणे सिद्धे पुनः अप्रत्यये इति ग्रहणं व्यर्थम्। व्यर्थं सत् ज्ञापयति। धातुग्रहणे पाणिनिसूत्रेषु धातुग्रहणे तदादिग्रहणम् इति। तथा च विश्वग्देवयोश्च टेः अद्रियादेशः स्यात् अंशुधात्वादौ परे इत्यर्थः स्यात्। यदि अप्रत्ययः इति नास्ति तदा अंशुधात्वादौ उत्तरपदे परे इति। तथा सति विश्वगञ्चनम् इत्यत्रापि अंशुधात्वादि उत्तरपदं परम् अस्ति इति कृत्वा तत्रापि
अद्रियादेशः प्राप्नोति इति तद्वारणार्थम् अप्रत्ययग्रहणं चरितार्थं। तथा च इदानीं विश्वग्देवयोश्चटेरद्रियञ्च तावप्रत्यये इति सूत्रे अप्रत्ययग्रहणेन धातुग्रहणे तदादिग्रहणम् इति ज्ञापितम् अस्ति। ततश्च अतः कृकमि कंस कुंभपात्र कुशाकर्णीष्वनव्ययस्य इति सूत्रेपि कृ इति धातुग्रहणेन कृधात्वादि उत्तरपदं गृह्यते, कमिपदेनापि कमिधात्वादि उत्तरपदं गृह्यते। ततश्च अयः करोतीति अयः कार इति स्थिते कृधात्वाद्युत्तरपदस्य परत्वात् सकारादेशः भवति, पूर्वं ज्ञापनस्य फलम् इदम्। एवं अयस्कामः इत्यत्रापि एवमेव भवति इति स्थितिः। परं तथा च एतत् सर्वं यदि मनसि स्थाप्यते तदा अतः कृकमि कंस इति सूत्रे कंसग्रहणं व्यर्थं। कुतः? कविधातोः सप्रत्यये कंस इति भवति। तथा च एवं कमिधात्वादि उत्तरपदमेव भवति कंस इत्यपि। यथा काम इति कमिधात्वादि उत्तरपदं, तद्वत् कमिधात्वादि उत्तरपदमेव कंसपदमपि भवति। कुतः? कम् धातोः सप्रत्यये कृते कंसः इति निष्पन्नः शब्दः इति कृत्वा। अतश्च कमिग्रहणेनैव अयस्कंसः इत्यत्रापि तत्वे सिद्धे अतः कृकमि इति सूत्रप्रवृत्तौ सिद्धायां कवेः पृथक् कंसग्रहणं व्यर्थम् इति आशंका वर्तते। तादृश आशंका समाधानपरतया ऊणादयः अव्युत्पन्नानि प्रातिपदिकानि इति परिभाषा अवतारिता। तस्य अयमर्थः ऊणादिप्रत्ययान्तत्वेन व्याकरणान्तर अभिमतानि प्रातिपदिकानि प्रकृतिप्रत्ययविभागशून्यानि इति परिभाषायाः अर्थः। इत्युक्ते अत्र ऊणादयः इति पदेन न केवलम् ऊणादिप्रत्ययाः ग्राह्याः, किन्तु लक्षणया ऊणादिप्रत्ययान्तत्वेन व्याकरणान्तर अभिमतानि प्रातिपदिकानि इत्यर्थः लक्षणया स्वीकार्यः। अनन्तरं अव्युत्पन्नानि पाणिनिमते प्रकृतिप्रत्ययविभागशून्यानि। व्याकरणान्तरे ऊणादिप्रत्ययान्तत्वेन प्रकृतिप्रत्ययविभागवन्त्यपि प्रातिपदिकानि पाणिनिमते प्रकृतिप्रत्ययविभागशून्यानि इति परिभाषायाः अर्थः। ततश्च इदानीं कमधातोः औणादिके सप्रत्यये कंस इति शब्दः यद्यपि निष्पन्नः तथा च ऊणादिप्रत्ययान्तः, परन्तु कम् धात्वादिरेव, तथापि पाणिनिमते प्रकृतिप्रत्ययविभागशून्यत्वात् कंसशब्दस्य अव्युत्पन्नप्रातिपदिकत्वात् कमुधात्वादित्वं नास्तीति कृत्वा कमिग्रहणेन तत्र सत्वं न सिद्ध्यति इत्यभिप्रायेण पृथक् कंसग्रहणं कृतम्। अतः कंसग्रहणस्य चारितार्थ्यम् अस्ति इति तस्याः अभिप्रायः। तथा च इदानीं स्वांशे चारितार्थ्यमपि अस्माभिः प्रदर्शितम्। एवम् अस्य अन्यत्र फलमपि अस्माभिः वक्तुं शक्यते। इदानीं शङ्खः इत्यादिषु ख ठ इति प्रत्ययः, तादृश ऊणादिप्रत्ययाः, तादृश ऊणादिप्रत्ययानाम् आयनेयीनीयः फढ घ छ घां प्रत्ययादीनाम् इति सूत्रेण आयन्नादयः आदेशाः न भवन्ति पाणिनिदृष्ट्या तेषाम् अव्युत्पन्नत्वात् इति स्वांशे चारितार्थ्यम् अन्यत्र फलम् इत्यादिकं सर्वम् अस्माभिः एवं व्याख्यातुं शक्यते। इदानीं परिभाषायाः ज्ञापकं किम् इति किञ्चित् विचारयामः।
अत्र च ज्ञापकम् अतः कृकमिकंसकुम्भपात्रकुशकर्णीष्वनव्ययस्य इति सूत्रे विद्यमानं कंसग्रहणमेव इति कैयटादयः वदन्ति। तत्र उपपादनं पूर्वमेव कृतं। यदि गुणादयः गुणादिप्रत्ययान्तानि प्रातिपदिकानि यदि व्युत्पन्नानि स्युः तर्हि कमिग्रहणेनैव सिद्धे कंसग्रहणं व्यर्थम्। अतः गुणादयः अव्युत्पन्नानि प्रातिपदिकानि इति पूर्वमेव प्रतिपादितं खलु। गुणादीनां व्युत्पन्नत्वे कंसशब्दस्य कमिधातुनिष्पन्नत्वेन कमिग्रहणेनैव सत्वसिद्धौ कंसग्रहणं व्यर्थं सत् परिभाषां ज्ञापयति इति अत्र ग्रन्थस्य अभिप्रायः। भोः तथा मास्तु। कमिधातोः सप्रत्यये कंसः इत्येव किमर्थं स्वीकार्यं? तथा स्वीकारे वैयर्थ्यं भवति। कम् धात्वादि उत्तरपदपरत्वात् कमिधातुनैव सिद्ध्यति इति। परन्तु कसि धातोः नुमागमे इदितोनुं धातोः नुमागमे कंस अनुस्वारे कंस इति जाते पचाद्यचि कंस शब्दः निष्पद्यते। तस्मिन् परे सत्वविधानाय कंसग्रहणम् आवश्यकं। ततश्च कम् धातोः सप्रत्यये कृते कंसशब्दे परे सत्वार्थं यद्यपि कंसशब्दः नावश्यकः, परन्तु कसि धातोः पचाद्यचि निष्पन्ने कंसशब्दे परे सत्वार्थम् अपेक्षितं खलु। तस्य चारितार्थ्यमस्ति इति शंका जायते। चारितार्थ्यमस्ति चेत् ज्ञापकत्वं न भवति इति तत्र शंका जायते। तत्र इदं समाधानं कृतनुमागमस्य कसि धातोः अचि निष्पन्नस्य कंसशब्दस्य अनभिधानम् इति ज्ञायते। कुतः? कमेः सः कंसः इति भाष्ये उक्तम्। मन्ये प्रत्ययस्य लुक्स् लुपः इति सूत्रे भाष्ये एवं उक्तं। कंसशब्दनिर्वचनावसरे कमेः कम् धातोः सप्रत्यये कंसः निष्पद्यते इति तत्र उक्तम्। एवं ज्ञापकपरग्रन्थप्रामाण्यादपि तत्र कसि धातोः सप्रत्यये निष्पन्नः यः कंसशब्दः सः शिष्टलोके व्यवहृतो नास्ति। तस्मात् अथवा तेन तादृश कंसशब्देन शिष्टानां व्यवहारो न भवति। तादृश शब्दात् शिष्टानाम् अर्थबोधो न भवति। अतः अनभिधानम् इति अस्माभिः स्वीकार्यं। तथा च इदानीं कसेः अच् प्रत्यये कंसशब्दः निष्पद्यते इति वक्तुं न शक्यते। किन्तु कमधातोः सप्रत्यये कंसः इत्येव। ततश्च कमिधातुनैव सिद्धे पुनः कंसग्रहणं व्यर्थं सत् इमां परिभाषां ज्ञापयति इति सर्वं सुस्थम्। प्रत्ययस्य लुक्स् लुलुपः इति सूत्रे प्रत्ययग्रहणं किमर्थम् इति आक्षिप्य तदभावे कंसीय परशव्ययोर्यययौ लुक् च इति सूत्रविहितः लुक् प्रकृतेः स्यात् इति तन्निवृत्त्यर्थं प्रत्ययग्रहणं कर्तव्यम् इत्युक्तम्। तत्र प्रत्ययस्य लुक्स् लुपः इति सूत्रे प्रत्ययस्येत्यभावे यस्य कस्यचित् लोपः लुक्संज्ञको भवति। तथा च वस्तुतः तावत् प्रत्ययस्य लुक् शब्देन लोप एव लुक्संज्ञकः इति अस्माकम् अभिमतं। परन्तु इदानीं प्रत्ययस्य इत्यभावे यस्य कस्यापि लोपः लुक् शब्देन व्यवह्रियेत। तथा सति कंसीय परशव्ययोर्यययौ लुक् च इत्यत्र लुक् प्रकृतेरपि स्यात्। इदानीं कंसाय हितं कंसीयम् इति कंसशब्दात् ईय प्रत्ययः, अनन्तरं कंसीय शब्दात् यै प्रत्यये अनेन सूत्रेण कंसीया या इति स्थिते लुक् इति पदेन ईय प्रत्ययस्य लुक् अपेक्षितः, लुक् उद्दिष्टः सूत्रकारेण। तथा च आदिवृद्धौ कांस्य कांस्य कांस्यम् इति रूपम् अभिमतम्। परन्तु तत्र यदि लुक् प्रत्ययस्य इत्यस्य अभावे लुक् कस्या इति न ज्ञायते इति कृत्वा कंसीय परशव्ययोः यै ऐ प्रत्ययौ भवतः
प्रकृतेः लुक् स्यात् इत्यपि अर्थः भवेत् इति तद्वारणार्थं प्रत्ययग्रहणं कर्तव्यम् इत्युक्तम्। अनन्तरं क्रियमाणेऽपि प्रत्ययग्रहणे प्रकृत्यवयवयोः उप्रत्यय सप्रत्यययोः लुक् प्राप्नोति तन्निवृत्त्यर्थं कंसीय परशव्ययोरपि विशिष्टनिर्देशः कर्तव्यः इति उक्तम्। इत्युक्ते तत्र कंसीय इत्यत्र प्रथमतः कमुधातोः सप्रत्यये कंस इति जातं सप्रत्ययः। परशु शब्दे परान् तृणाति इति विग्रहे श्रुधातोः उप्रत्यये परशु इति भवति। इदानीं कंसीय परशव्य शब्दान्तर्गततया सप्रत्ययः उप्रत्ययोऽप्यस्ति, तयोरपि लुक् स्यात्। इदानीं प्रत्ययग्रहणेपि प्रत्ययस्य लुक् लोपः इति सूत्रे प्रत्ययस्य इति ग्रहणेपि कंसीय परशव्ययोः यै ऐ प्रत्ययो भवतः। अनन्तरं प्रत्ययस्यैव लुकु। इदानीं कः प्रत्ययः इत्युक्ते कंसीय परशव्य शब्दयोः मध्ये विद्यमानः यः सप्रत्ययः उप्रत्ययश्च उडादिकः उप्रत्ययः तस्यापि लुक् प्राप्नोति। अतः विशिष्टनिर्देशः कर्तव्यः इत्युक्ते कंसीय परशव्ययोर्ययौ भवतः क्षयतोश्च लुक् भवति इति वक्तव्यम् इति वार्तिककृता उक्तम्। अनन्तरं भाष्यकारेण नैषदोषः उणादयः अव्युत्पन्नानि प्रातिपदिकानि इत्युक्त्वा भाष्यकृता प्रकृतपरिभाषया तद्वार्तिकं प्रत्याख्यातम्। अतश्च इदानीं पाणिनेः सम्मतः पक्षः उणादयः व्युत्पन्नानि प्रातिपदिकानि इत्येव। अतश्च अस्मिन् शास्त्रे उणादयः व्युत्पन्नानि प्रातिपदिकानि इति परिभाषा प्रत्ययस्य लुक् श्लुलूपः इति सूत्रभाष्य सिद्धा भाष्ये उट्टङ्किता इति स्पष्टं ज्ञायते। परन्तु नुबुल्तृचौ इति सूत्रभाष्ये उणादयः व्युत्पन्नानि प्रातिपदिकानि इति पक्षान्तरमपि दर्शितं। तत् कथमिति चेत् नुबुल्तृचौ इति सूत्रभाष्ये तृचः चकारः किमर्थः इति शङ्कां कृत्वा चितः अन्तः उदात्तो भवति इति उदात्तस्वरार्थम् इति प्रथमतः समाधानमुक्तम्। अनन्तरं प्रकारान्तरेण स्वरः सिद्ध्यति इति स्वरा तन्निराकृत्य विशेषणार्थस्तर्हि चकारः इत्युक्तं। ततः क्व विशेषणार्थः इति पृष्टे अप्तृन् तृचु स्वसृ नप्तृ नेष्टृ इत्यादि सूत्रे तृच् पदेन अस्य ग्रहणं भवेत् इति विशेषणार्थः इत्युक्ते प्रत्ययविशेषसूचनार्थः चकारः इति उक्तं। यदि अत्र तृ इत्येव यदि उच्येत नुल् तृचौ इत्यत्र चकारं विना नुवुल् तृ अथवा तृण्वुलौ इति वा यदि उच्येत तदा अप्तृन् तृ इति सूत्रेण उपधादीर्घः यथा धातारौ इत्यादौ भोक्तारौ इत्यादौ यत्र यथा दीर्घः भवति तथा मातरौ मातरः पितरौ पितरः इत्यत्रापि प्राप्नोति। तत्र तेषां तृ इति उणादिप्रत्ययेन निष्पन्नत्वात् अतः तत्रापि अप्तृन् इति दीर्घः प्राप्नोति इति चकारग्रहणस्य प्रयोजनम् उक्त्वा अनन्तरं किमुक्तम् इदमपि तदर्थमपि नापेक्षितं। सूत्रे अप्तृन् तृचु स्वसृ नप्तृ नेष्टृ त्वष्टृ क्षतृ होतृ पोतृ प्रशास्त्रूणाम् इत्यत्र स्वसृ नप्त्रादिग्रहणं कृतं तत् नियमार्थं भविष्यति। तेन उणादिनिष्पन्नानां यदि उपधादीर्घः तर्हि स्वस्रादीनामेव न अन्येषां तेन पितृमातृ शब्दयोः उपधादीर्घो न भवति इति नियमार्थत्वेन निराकरणं कृतम्। यदि उणादयः अव्युत्पन्नानि इत्येव यदि सिद्धान्तः स्यात् तर्हि उणादिनिष्पन्नेषु मात्रादिशब्देषु प्रकृतिप्रत्ययविभाग अभावेन तृप्रत्ययान्तत्वाभावात् तृ इति विनाचकारं निर्देशेपि दीर्घ अप्राप्त्या तृचश्चकारस्य तत्र विशेषणार्थत्वकथनम् असङ्गतं स्यात्। अनेन ज्ञायते उणादयः व्युत्पन्नानि इति पक्षोऽपि पाणिनिसम्मतः
इति अत्र गुणादयः व्युत्पन्नानि प्रातिपदिकानि इति ण्वुल्तृचौ भाष्ये उक्तम् इति कथनानन्तरं ग्रन्थकृता उक्तं वस्तुतः नायं भाष्यसम्मतः सिद्धान्तः अयम् इत्युक्ते उणादयः व्युत्पन्नानि प्रातिपदिकानि इति पक्षः न भाष्यसम्मतः इत्याशयेन मूले उक्तम् उणादयः व्युत्पन्नानीति यदुक्तं तत् शाकटायनादिरीत्या पाणिनेस्तु अव्युत्पत्तिपक्ष एव इति उणादयो बहुळम् इति सूत्रे शब्देन्दुशेखरे निरूपितम् इति आयनेयीनीययः फटकचगां प्रत्ययादीनाम् इति सूत्रे भाष्ये च स्फुटमेतत् इति च इति तत्र मूले उक्तम्। इदानीं तस्य आशयं शब्देन्दुशेखरस्य कञ्चित् भागम् अपि प्रदर्श्य व्याख्यास्यामि। प्रायः उणादिसूत्रप्रत्ययान्ताः रूढिशब्दाः अवयवार्थशून्याः असन्तमपि अवयवार्थम् आश्रित्य व्युत्पाद्यन्ते। तत्रापि प्रायः कर्तरि बाहुलकात् अन्यत्रापि इति बोध्यम्। तत्रापि प्रायः वर्तमानकाल एवेति भूते इति सूत्रे भाष्ये सूचितम् इति इत्यादि कंचन अंशं प्रतिपाद्य उणादयो बहुळम् इति सूत्रे शब्देन्दुशेखरे अत्र वदन्ति इत्यादिना बहु विस्तरेण उणादयः व्युत्पन्नानि प्रातिपदिकानि इत्येव पक्षः भाष्यसम्मतः इत्यंशः निरूपितः। तत्र यथाशक्ति पश्यामः। कृ वा पा जि मि स्वदि साध्यशुभ्यः उण् इति इत्यादि सूत्राणि सर्वं नाम धातुजम् इति नैरुक्तमतानुसारि शाकटायनादि प्रणीत व्याकरणान्तरात् अभियुक्तैः संगृहीतानि। तत्र उणादि सूत्रेषु प्रथमसूत्रं कृवापाजी इत्यादि सूत्रं तदारभ्य पंचपाद्यां यानि सूत्राणि वर्तन्ते तानि सूत्राणि नैरुक्तमतानुसारि शाकटायनादि प्रणीत व्याकरणान्तरात् अभियुक्तैः संगृहीतानि। अतएव उणादयो बहुळम् इति सूत्रे बहुलवचनं किमर्थम् इति प्रतीकमादाय उणादीनां शास्त्रान्तरपठितानां साधुत्वाभ्यनुज्ञानार्थम् उणादयः इत्येव अस्तु किमर्थं बहुलग्रहणम् इति भावः इति कैयटेन उक्तम्। तत्र बहुलग्रहणं किमर्थम् इत्युक्ते उणादयः इत्येव सूत्रं पर्याप्तं। तेन शास्त्रान्तरे उणादिप्रत्ययान्तत्वेन प्रसिद्धानि यानि प्रातिपदिकानि बहुलं साधूनि भवन्ति इति अर्थः। अतश्च तदर्थं बहुलग्रहणं किमर्थम् इति बहुलग्रहण किमर्थम् इति प्रष्टुः आशयवर्णनावसरे कैयटेन उक्तम् उणादीनां शास्त्रान्तरपठितानां साधुत्व अभ्यनुज्ञानार्थम् अस्तु उणादयः इत्येव सूत्रमस्तु इति कैयटेन उक्तम्। न हि एषां पाणिनीयत्वे शास्त्रान्तर शब्दप्रयोगः युज्यते। इदानीं पाणिनिसूत्र उणादीनां पाणिनिसूत्रत्वं नास्ति इति अत्र कैयटवचनात् शास्त्रान्तर इति कैयटवचनात् स्पष्टतया ज्ञायते। अनन्तरं प्रायः अतएव अमेर्गुरिश्च लोवा इति उणादिसूत्रैः बोधित साधुत्वानाम् अपि अंगुली लोम शुक्लादीनां साधुत्वाय रस्य लत्वार्थं कृपोरोलः इति सूत्रे वचनमारब्धं वार्तिककृता बाहुलकं प्रकृते स्तनुदृष्टेः प्रायः समुच्चयनादपि तेषां कार्यविशेषविधेश्च तदुक्तं नैगम रूढिभवं हि सुसाधु इति बहुल प्रयोजनम् उक्तम्। शास्त्रान्तरे तन्वीभ्यः प्रकृतिभ्यः उणादयो दृश्यन्ते प्रत्ययाः अपि प्रायेण समुचिताः। दृश्यन्ते प्रत्ययाः प्रायेण समुचिताः न सर्वे तथा कार्याण्यपि सशेषाणि कृतानि अतः बाहुलकम् उक्तम्।
వైదికానాం రూఢానాం సంజ్ఞాశబ్దానాం చ సర్వేషాం ప్రాతిస్వికరూపేణ సాధుత్వబోధనస్య అశక్యత్వాత్ శాస్త్రాంతరే ప్రాయః సముచ్చయనాది కృతం తేషాం సాధుత్వాభ్యనుజ్ఞానాయ చ అనేన ఆచార్యేణ పాణినినా బహుళగ్రహణం కృతం తేన అత్ర వ్యాకరణే సర్వేషాం సంగ్రహాత్ అసందిగ్ధం సాధుత్వం బోధితం పాణిని శాస్త్రబోధితానామేవ ఇదానీం సాధుత్వాత్ ఇత్యుక్తం. తతః నను కేతే వైయాకరణాః యైః నైగమరూఢిభవానాం ప్రకృతిప్రత్యయ విభాగేన వ్యుత్పాదనం కృతం ఇతి శంకాయాం తత్ర ఉక్తం వార్తికకృత నామ చ ధాతుజమాః నిరుక్తే వ్యాకరణే శకటస్య చ తోకం ఇతి. నిరుక్తే ఇత్యుక్తే నైరుక్త వ్యాకరణే శాకటాయనశ్చ సర్వం నామ ధాతుజమాః ఇతి. తథా చ తే వ్యుత్పత్తివాదినః ఏవంచ పాణినిః న తద్వ్యుత్పత్తివాది ఇది స్పష్టమేవ ఉక్తం. నను యత్ర అవయవార్థానుగమో నాస్తి తత్ర కథం వ్యుత్పాదనం శక్యం అత ఉక్తం యన్న విశేష పదార్థ సముత్థం ప్రత్యయతః ప్రకృతేశ్చ తదూహ్యం ఇది. అవయవార్థ జ్ఞానపూర్వకం న తత్ర సముదాయార్థ ప్రతీతిః శాస్త్రజ్ఞానాం ఇత్యర్థః. ఉక్త ప్రత్యయ సాదృశ్యం దృష్ట్వా తదితరో భాగః ప్రకృతిత్వేన కల్ప్యః. ఉక్త ప్రత్యయ సాదృశ్యం దృష్ట్వా తదితరో భాగః ప్రకృతిత్వేన కల్ప్యః. ఉక్త ప్రకృతి సాదృశ్యం దృష్ట్వా తదితరః ప్రత్యయత్వేన కల్ప్యః. నైవం సర్వత్ర ఊహః కార్యః కింటు సాధుత్వేన అభిమతాసు సంజ్ఞాస్వేవ ఇత్యుక్తం. సంజ్ఞాసు ధాతురూపాణి ప్రత్యయాశ్చ తతః పరే కార్యాద్విద్యాదనుబంధం ఏతత్ శాస్త్రం ఉణాదిషు ఇతి. ఏవం ప్రకృతి ప్రత్యయ ఊహః న కేవలం తన్మాత్రం న ఏతదుపలక్షణం కార్యాంతరాణమపి తదుక్తం కార్యం సశేష విధేశ్చ కార్య సశేష విధేశ్చ ఇతి. అనేన భాష్యవార్తిక సమూహేన ఉణాదయో బహుళం ఇది వ్యాకరణాంతర వ్యవస్థాపకం ఇది స్పష్టమేవ ఉక్తం. ఉణాద్యంతాః ఏ శాస్త్రాంతరే వ్యుత్పాదితాః శబ్దాః తత్ర బహుళమితి వక్తవ్యం. వర్తమానే చ తే వక్తవ్యాః భూతేపీతి వక్తవ్యం ఇది సూత్రార్థశ్చ సూచితః. స్వశాస్త్రే తేషాం సాధుత్వబోధనంచ ఏతావతైవ కృతం. పాణినేస్తు తేషు అవ్యుత్పత్తిపక్ష ఏవ అభిమతః తదుక్తం. ఆయనేయీనీయ ఫటకచఘాం ప్రత్యయాదీనాం ఇది సూత్రే భాష్యే ప్రాతిపదిక విజ్ఞానాచ్చ భగవతః పాణినే సిద్ధం ఇతి. తత్ర పాణినేః ఇత్యుక్త్యా తస్య అవ్యుత్పన్నాని ఉణాదయః ప్రాతిపదికాని ఇది సూచితం. సర్పిషా యజుషా ఇత్యాదౌ సర్పిష్ యజుష్ సర్పిస్ యజుస్ ఇది ఉణాది ప్రత్యయాంతత్వేన ప్రసిద్ధా ఏ శబ్దాः తత్ర షత్వం న ప్రాప్నోతి ఆదేశ ప్రత్యయోः ఇది సూత్రేణ. యది ప్రకృతి ప్రత్యయ విభాగः పాణినేः నాస్తి తర్हि తత్ర షత్వం కథం సిద్ధ్యతి ఇత్యుక్తే తత్ర బహుళగ్రహణాత్ ఏవ సిద్ధ్యతి. బహుళగ్రహణాత్ అప్రత్యయత్వేపి షత్వకార్యం సిద్ధ్యతి ఇతి వా తత్ర బహుళగ్రహణాత్ ప్రత్యయత్వం సిద్ధ్యతి ఇతి వా కిమపి కల్పనీయం. అత ఏవ ఆదేశ ప్రత్యయయోః ఇతి సూత్రే కృసరోర్వసంతం ఇత్యాదౌ వ్యాకరణాంతరే సరకం ఆది ప్రత్యయోక్తేః షత్వం ఆశంక్య సిద్ధాంతినా ఉణాదయో వ్యుత్పన్నాని ఇత్యుక్తం. తతః సర్పిషా ఇత్యాదౌ షత్వం దృశ్యతే. తాదృశేషు షత్వ విషయ ఉదాహరణేషు అవ్యుత్పత్తిపక్షాశ్రయణం న శక్యం కర్తుం సర్పిషా ఇత్యాదౌ షత్వ అనాపత్తేః ఇతి శంకితే సిద్ధాంతినా ఉక్తం. ఏవం తర్హి బహుళవచనాత్ సిద్ధం బహుళం ప్రత్యయ సంజ్ఞా భవతి ఇత్యుక్తం. బహుళం ఇత్యుక్తేః అవ్యుత్పన్నత్వేపి ప్రత్యయ సంజ్ఞా నిమిత్తం కార్యం భవతి.
एवमादीन् विषयान् प्रतिपाद्य उणादयः अव्युत्पन्नानि इत्येव भाष्यसम्मतः पन्थाः इति शेखरे प्रतिपादितम्। एवं आयनीयः इति सूत्रे भाष्ये शमेः खप्रत्यये शङ्खः ढप्रत्यये षण्ढः इत्यत्र खादेः ईनाद्यादेशवारणाय धातोः विहितप्रत्ययानां आयन्नादयो न भवन्ति इति प्रथमतः ज्ञापनं कृतं। ऋते रियङ् इति इयङ् वचनात् तत्र धातोर्विहित खादिप्रत्ययानां आयन्नादयो न भवन्ति। यदि भवन्ति, यदि पाणिनेः तानि इष्टानि, तदा ऋतेः छङ् इत्येव उक्तं स्यात्, तथा सति छस्य ईयादेशः भवति, इयङ् इति सिद्ध्यति। तथा अकरणात् धातोः विहितानां खादीनां फादीनाम् आयन्नादयो न भवन्ति इति ज्ञाप्यते इत्यादि ज्ञापकान्तरम् उक्त्वा अन्ततः परातिपदिकविज्ञानाच्च पाणिनेः सिद्धम् इति समाधानान्तरम् उक्तं वार्तिककृता। परातिपदिकविज्ञानाच्च भगवतः पाणिनेः आचार्यस्य सिद्धम् उणादयः अव्युत्पन्नानि प्रातिपदिकानि इति। एवं वार्तिकभाष्यकाराभ्याम् एवं व्याख्यानात् पाणिनेः अव्युत्पत्तिपक्ष एव प्रधानतया अभिमतः पक्षः। तत्र तत्र व्युत्पत्तिपक्षमाश्रित्य यानि कार्याणि साधितानि तानि सर्वाण्यपि बहुलग्रहणात् साधनीयानि इति तस्य अभिप्रायः इति शब्देन्दुशेखरे अतिविस्तरेण निरूपितम्। अतः अयमेव अर्थः अत्र अनुसन्धेयः। एवञ्च उणादयो व्युत्पन्नानि प्रातिपदिकानि इति पक्षः एतावत्पर्यन्तम् अस्माभिः व्याख्यातः, सम्यक् गृहीतः इति च चिन्तयामि। इतः परं प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषायाः एकदेशं पाठयामि। तत्र अवतरणिकाग्रन्थविचारः। सनाद्यन्ताधातवः इति सूत्रेण सनाद्यन्तस्य विधीयमाना धातुसंज्ञा देवदत्तश्चिकीर्षति इत्यादौ देवदत्तश्चिकीर्ष इत्यादि समुदायस्यैव स्यात्। सा च नेष्टा चिकीर्ष इत्येतन्मात्रस्यैव धातुसंज्ञा इष्टा, सा च न स्यात्। यतोहि इदानीं सनाद्यन्ताधातवः इति सूत्रं सनादिप्रत्ययान्तं धातुसंज्ञकं भवति इति बोधयति। इदानीं सनाद्यन्तम् इत्युक्ते देवदत्तश्चिकीर्ष इत्यत्र चिकीर्ष इति ग्रहीतुं शक्यते, देवदत्तश्चिकीर्ष इति पर्यन्तमपि ग्रहीतुं शक्यते विनिगमनाविरहात्। तथा च देवदत्तश्चिकीर्ष इत्यस्य सन्नन्तत्वं यदा स्वीक्रियते तदा देवदत्तश्चिकीर्ष इत्यस्य धातुसंज्ञा स्यात्। ततश्च देवदत्तश्चिकीर्ष इति चेतत् शब्दावयवगत देवदत्तशब्दोत्तरस्य सुपः सुपो धातुप्रातिपदिकयोः इति सूत्रेण लुगापत्तिश्च भवति। तदेव पुनः व्याख्यास्यामि। सनाद्यन्ताधातवः इति सूत्रस्य अयमर्थः। सनादि इत्युक्ते सन् कियच् काम्यच् कियङ् कियश् आचारक् विपु निच् यङ् यक् आय इयङ् निङ् इति प्रत्ययः सनादिप्रत्ययः सनादयः। एतदन्तम् एतदन्यतमप्रत्ययान्तं शब्दस्वरूपं धातुसंज्ञं भवति इति सनाद्यन्ताधातवः इति सूत्रस्य अर्थः। प्रकृते देवदत्तश्चिकीर्ष इत्येतस्य शब्दभागस्य अन्ते सन् प्रत्ययः अस्ति इति कृत्वा देवदत्तश्चिकीर्ष इति शब्दस्वरूपं सन्नन्तं भवति इति कृत्वा सनाद्यन्ताधातवः इति सूत्रेण विधीयमाना धातुसंज्ञा देवदत्तश्चिकीर्ष इत्यस्य सम्पूर्णस्य स्यात्। तथा सति सम्पूर्णस्य स्यात् इत्युक्ते चिकीर्षमात्रस्य इष्टं न स्यात् इति। तथा सति तदवयवस्य देवदत्तशब्दोत्तरवर्तिनः सुपः सुपो धातुप्रातिपदिकयोः इति सूत्रेण लुगापत्तिः च। एवम् अयम् एको दोषः। एवं देवदत्तशब्दसत्त्वे
चिकीर्ष इत्येतन्मात्रस्यैव सन्नन्तत्वं भवति इति वक्तुं न शक्यते। कश्चित् ब्रूयात् चिकीर्षा इत्येव खलु सन्नन्तं भवति, देवदत्तश्चिकीर्षा इति कथं भवति? चिकीर्षा इति स्वीकृत्य चिकीर्षा इत्यस्य सन्नन्तत्वं स्वीकृत्य धातुत्वं वदामः इति। भवतु देवदत्त इत्यस्य सन्नन्तत्वेन धातुत्वं भवति चेत् भवतु नाम, परन्तु देवदत्तशब्दसत्त्वे चिकीर्ष इत्येतस्यैव सन्नन्तत्वं देवदत्तविशिष्टस्य सन्नन्तत्वं नास्ति इति वक्तुं न शक्यते। अतः देवदत्तश्चिकीर्ष इत्यस्यापि धातुत्वं स्यात्। ततश्च चिकीर्ष इत्येतन्मात्रस्य इष्टात् धातुसंज्ञा न स्यात्। तथा सति देवदत्तः अचिकीर्षत् इत्यादौ अडागमादिकं चिकीर्षतेः प्राक् न स्यात्, किन्तु देवदत्तशब्दात् प्रागपि स्यात् इति एका शंका। परन्तु एषा शंका सनाद्यन्ताधातवः इति सूत्रार्थं यः गृहीतवान्, यथाश्रुतरीत्या यः गृहीतवान्, तस्य मनसि एषा शंका जायते। एवमेव अन्यापि शंका, देवदत्तश्चिकीर्षति इत्यस्य वाक्यसंस्कारपक्षे देवदत्ता सु कृ सा इति संपूर्णस्य भागस्यैव सन्नन्तत्वात् धातुसंज्ञायाम् एकाचो द्वे प्रथमस्य इत्यधिकारस्थेन संज्ञोः इति सूत्रेण सन्नन्तत्वप्रयुक्तद्वित्वं प्रथमैकाचः देव इत्यस्य स्यात्, तच्च नेष्टं कृ इत्यस्यैव इष्टं तदपि न स्यात्। इदानीं वाक्यसंस्कारपक्षः इत्युक्ते देवदत्तश्चिकीर्षति इति वाक्यम् एकं स्वीकृत्य तत्र समूहं पदसमूहरूपं वाक्यं संस्कार्यत्वेन स्वीकृत्य प्रकृतिप्रत्ययादिकं पृथक् पृथक् संस्थाप्य अन्वाख्यान शब्दसाधुत्व निरूपणं वाक्यसंस्कारपक्षः। केवलं पदमात्रं संस्कार्यत्वेन स्वीकृत्य यत्र मध्ये प्रकृतिप्रत्ययमात्र विभागं कृत्वा यदा अन्वाख्यानं क्रियते सः पदसंस्कारपक्षः इत्युच्यते। इदानीं देवदत्तश्चिकीर्षति इति वाक्यं यदा संस्कार्यत्वेन स्वीक्रियते तदा अस्माभिः देवदत्ता सु कृ सा ति इति प्रथमतः अवयवान् पृथक् पृथक् संस्थाप्य अनन्तरं संस्कारः आरम्भणीयः। एतादृश स्थितौ वाक्यसंस्कारपक्षे देवदत्ता सु कृ सा इत्यत्र सन्नन्तत्वम् अस्ति। अतः सन्नन्तत्वात् सनाद्यन्ताधातवः इति सूत्रेण धातुसंज्ञा भवति। अनन्तरं संज्ञोः इति सूत्रेण द्वित्वं प्राप्नोति। द्वित्वं कस्य भवति इत्युक्ते प्रथमस्य एकाचः भवति इति बोध्यते। एकाचो द्वे प्रथमस्य इति सूत्रसहकृतेन संज्ञोः इति सूत्रेण प्रथमस्य एकाचः। इदानीं देवदत्तासु कृ सा इत्यत्र प्रथम एकाच् देव इति भवति, तस्य स्यात्, तच्च नेष्टं कृ इत्यस्यैव इष्टं तदपि न स्यात् इति शंका। एवं देवदत्तो गार्ग्यः इति वाक्ये देवदत्तासु गार्ग्यासु इत्यत्र देवदत्तासु गार्ग्या इति समुदाये यैरूप तद्धितप्रत्ययः अन्तावयवतया अस्ति इति कृत्वा कृत्तद्धितसमासाश्च इति सूत्रेण तद्धितान्तत्वप्रयुक्ता प्रातिपदिकसंज्ञा देवदत्तासु गार्ग्या इति समुदायस्य स्यात्। तद्धितान्तत्वं वर्तते। तद्धितान्तत्वं नाम तद्धितप्रत्ययः अन्ते यस्य समुदायस्य वर्तते सः समुदायः तद्धितान्तः। इदानीं या इति तद्धितप्रत्ययः देवदत्तासु गार्ग्या इति समुदायस्य अन्ते वर्तते। अतः तद्धितान्तत्वात् प्रातिपदिकसंज्ञा भवति, प्रातिसंज्ञा प्राप्नोति। सत्यां प्रातिपदिकसंज्ञायां देवदत्तोत्तरवर्तिनः सुपः सुपो धातु प्रातिपदिकयोः इति सूत्रेण लुगापत्तिः। गार्ग्य इत्येतन्मात्रस्य इष्टा प्रातिपदिकसंज्ञा न स्यात्। देवदत्तशब्दसत्त्वे गार्ग्या इत्येतन्मात्रस्यैव तद्धितान्तत्वम् इति नियन्तुम् अशक्यत्वात् गार्ग्यायणः इत्यादौ गार्ग्यशब्दादेव इष्टं फक् प्रत्ययादिकं न स्यात्, किन्तु देवदत्त
शब्द विशिष्टात् गार्ग्य शब्दादेव स्यात् तच्च नेष्टम् इत्यादि अनिष्टानि बहूनि आपद्यन्ते। एतादृशस्थले कथम् इष्टसिद्धिः कथं वा अनिष्टवारणम्, एतादृशस्थले कथम् इष्टसिद्धिः कथं वा अनिष्टवारणम् इति शंका वर्तते। एतत् शंका समाधानपरतया अवतारिता प्रत्ययग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा। इदानीं परिभाषायाः अर्थः कः इति पश्यामः। व्याकरणे यत्र प्रत्ययग्रहणं वर्तते तत्र यस्मात् प्रकृतिविशेषात् सः प्रत्ययो विहितः, यस्मात् प्रकृतिविशेषात् सः प्रत्ययो विहितः तत्प्रकृत्यादेरेव यश्च प्रत्ययो विहितः तत्प्रत्ययान्तस्यैव शब्दस्वरूपस्य ग्रहणं भवति। व्याकरणे यत्र प्रत्ययग्रहणं वर्तते तत्र यस्मात् प्रकृतिविशेषात् सः प्रत्ययो विहितः तत्प्रकृत्यादेरेव यश्च प्रत्ययो विहितः तत्प्रत्ययान्तस्यैव शब्दस्वरूपस्य ग्रहणं भवति तेन प्रत्ययग्रहणेन, न तु तत्प्रत्ययान्तमात्रस्य इति एतत् परिभाषार्थः। तथा च सन्नन्ततदादिरेव धातु संज्ञा विधायके सनाद्यन्त शब्देन ग्राह्यः, न तु सन्नन्त शब्द मात्रम्। प्रकृते देवदत्तश्चिकीर्षति इत्यत्र देवदत्तासु क्रूसा इत्यत्र सन्प्रत्ययः कृधातोरेव विहितः। इह च यस्मात् कृधातोः सन्प्रत्ययो विहितः सः आदिर्नास्ति। कुत्र? देवदत्तासु क्रूसा इत्यत्र यस्मात् सन् विहितः कृधातोः विहितः, सः कृधातुः आदौ नास्ति। कुतः? देवदत्तशब्दः आदौ वर्तते। यः आदौ वर्तते देवदत्तशब्दः तस्मात् सन्न विहितः। अतः अत्र देवदत्तासु कुरु सा इति सन्नन्तपदेन स्वीकर्तुं न शक्यते। किन्तु यस्मात् सन्प्रत्ययो विहितः कृधातुः तदादेः तदन्तस्यैव सन्नन्तस्यैव सन्नन्तपदेन ग्रहणं। तथा च चिकीर्षा इत्यस्यैव सन्नन्तत्वात् तस्यैव सनाद्यन्ताधातवः इति सूत्रेण धातुसंज्ञा भवति, न तु देवदत्तविशिष्टस्य चिकीर्षशब्दस्य। एवं देवदत्तश्चिकीर्षति देवदत्तासु क्रूसाति इति दशायां वाक्यसंस्कारपक्षे देवदत्तासु क्रूसा इति सम्पूर्णस्य भागस्यैव सन्नन्तत्वात् धातुसंज्ञायाम् एकाचोद्वे प्रथमस्य इति अधिकारस्थेन संज्ञोः इति सूत्रेण सन्नन्तत्वप्रयुक्तद्वित्वं देव इत्यस्य स्यात् इति या शंका कृता सापि न तिष्ठति। देवदत्तश्चिकीर्ष इत्यस्मिन् सन्नन्ततदादित्व अभावात् क्रूसा इत्यस्यैव सन्नन्ततदादित्वात् क्रू इत्यस्यैव क्रूसा इत्यस्यैव सन्नन्त तदादित्वात् धातु संज्ञा भवति। क्रू इत्यस्यैव इष्टं द्वित्वं सिद्ध्यति, देव इत्यस्य तु न भवति। पूर्वं यदुक्तं देवदत्तश्चिकीर्षति इत्यत्र देवदत्तश्चिकीर्ष इत्यस्य धातुत्वे सन्नन्तत्वेन धातुत्वे देव इत्यस्य द्वित्वं स्यात् इति या आपत्तिः कृता तद्विषये केचन वदन्ति देवदत्तादेः संज्ञोः इति द्वित्वापत्तिस्तु नोद्भाव्य तत्र अनभ्यासस्य इत्यनुवर्तते। तच्च अनुवृत्तम् अनभ्यासस्येति बहुव्रीहि बलात् सन्नन्तस्यैव विशेषणं भवति। तथा च तेन अनभ्यासस्यैव सन्नन्तस्य द्वित्वविधानात् देवदत्तश्चिकीर्ष इत्यस्य द्वित्वप्राप्तिः न भवति। तत्र अस्य साभ्यासत्वात् न च वाक्यसंस्कारपक्षे देवदत्तासु क्रूसा इति दशायाम् इत्युक्ते अनभ्यासदशायां सन्नन्ते अनभ्यासत्वस्य सत्वात् प्रथममेव देवादेः द्वित्वापत्तिः सा च अनया परिभाषया निवार्यते इति कथं नोच्यते इति नैव शंकितुं शक्यते। कुतः? व्यवस्थितयोर्द्वयोः पक्षयोः
अन्यतरपक्षेण लक्ष्यनिर्वाहे पक्षान्तरेण दोषदानस्य अनौचित्यात् तथा च सुपोलुगापत्तिवारणमेव परिभाषा फलं न तु देव्वित्यस्य द्वित्ववारणम् इति वदन्ति। पदसंस्कारपक्षेण लक्ष्यनिर्वाहो भवति। तत्र इदानीं देवुसु देवदत्तासु क्रूसा इत्यादि स्थापना अस्ति। देवदत्तः इति पृथक् संस्क्रियते, चिकीर्षति इति पृथक् संस्क्रियते। अनन्तरं देवदत्तः चिकीर्षति इत्यनयोः सम्बन्धो भवति। इदानीं तत्र सन्नन्तत्व देवदत्तश्चिकीर्षा इत्यस्य सन्नन्तत्वप्रयुक्तधातुसंज्ञा पदसंस्कारपक्षे न भवति, किन्तु वाक्यसंस्कारपक्षे एव। पदसंस्कारपक्षेण लक्ष्यनिर्वाहे वाक्यसंस्कारपक्षेण दोषदानं तद्वारणाय एतत् करणं च अनुक्तम् इति तेषाम् अभिप्रायः। अन्ये तु वदन्ति सतिसम्भवे पक्षद्वयेपि लक्ष्यनिर्वाहकरणम् उचितम्, अतः वाक्यसंस्कारपक्षेपि लक्ष्यनिर्वाहाय परिभाषा आवश्यकी इति अन्ये वदन्ति। अतश्च एवं प्रत्ययग्रहणपरिभाषायाः अवतारिकाग्रन्थः, तत्र परिभाषार्थः, तत्र लक्ष्येषु सङ्गमनम् इत्यादिकं कृतम्। अवशिष्टांशः अनन्तरपाठे अध्याप्यते, तत्र पश्यामः। धन्यवादाः।